ओम श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्याम्बरधरं श्वेतच्छत्रधुरागादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणीकुर्वाणं सूर्यग्रहस्य आग्नेये दिग्भागे वृत्ताकारमण्डलयं गोतण्डुलधान्योपरि एतत् चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि अधिदेवताम् ओम हरिः ओम अधिदेवतामावाहयामि प्रत्यधिदेवताम् साङ्गं सायुधं स्वाहं शक्ति पत्नी पुत्रवार समेतो अधिदेवता प्रत्यधिदेवता सहित चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि ओम हरिः ओम सूर्यग्रहस्य दक्षिणदिग्भागे यमं यमोधाधार पृथिवीं अधिदेवताम् एतत् अधिरक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्याम्बरधरं रक्तच्छत्रधुरागादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणीकुर्वाणं सूर्यग्रहस्य दक्षिणदिग्भागे दक्षिणाभिमुखे एतत् त्रिभुजाकारमण्डले स्वामिने नमः एतत् अङ्गारकग्रहमावाहयामि अधिदेवताम्